धियां पतिर्पतिः पतिर्गतिश्चान्दकवृष्णिसात्वतां प्रसीद। अनन्तरं पुनः यदङ्ग्रभिध्यानसमाधिधौतया धिया अनुपश्यन्ति हि तत्त्वमात्मनः वदन्ति च एतत् कवयो यथा रुचि समे मुकुन्दो भगवान् दत्ताम् इति वदति। ब्रह्मगतिं ब्रह्म विन्दन्ति हि ब्रह्मगतिं ब्रह्मणः गतिं विन्दन्ति इति उक्तम्। परोक्षम् अपरोक्षज्ञानं च अभिप्रेतं तत्र। अर्थात् कर्मणा किम् अस्माकम् उपलभ्यते इति चेत् कर्मणा किञ्चित् परोक्षज्ञानम् अनन्तरम् अपरोक्षज्ञानं च अस्माकम् उपलभ्यते। तत्र कर्म साक्षात् अपरोक्षज्ञानं न जनयति। यतः कृतेऽपि कर्मणि बहु कर्म क्रियते। किं तत् कर्म? देवस्थानं गत्वा प्रदक्षिणनमस्कारादिकं करणम्, अनन्तरं पुनः वारं वारं भूयो भूयः श्रीकृष्णस्य कीर्तनादिकम्, उपवासादिकं, तीर्थक्षेत्राणाम् अटनम् इत्यादिकं सर्वं कर्म इत्युच्यते। एतत् कर्म क्रियते वा न वा? कर्म क्रियते। एवञ्च कर्मणः सकाशात् अस्माकं साक्षात् पुनः परोक्षज्ञानं वा अपरोक्षज्ञानं वा न भवति। तन्न भवति। न भवति। कर्मणि यतः कर्म कृतं भगवद्विषयकपरोक्षज्ञानं न सञ्जातम्, अपरोक्षज्ञानं न सञ्जातम्। इदानीं प्रातरारभ्य सायं पर्यन्तं मायापुरप्रदेशे तत्र तत्र श्रीकृष्णमन्दिरस्य समीपे अटनं, तत्र सेवाकार्यस्य करणम् इत्यादिकं सर्वं क्रियते। किं परोक्षज्ञानं जायते वा अथवा अपरोक्षज्ञानं जायते वा? किमपि न जायते कर्मणा। उपवासादिव्रतादिकं क्रियते, किमपि जायते वा? परोक्षज्ञानं नाम किं? वेदान्तजन्यज्ञानं। केवलं कर्मकरणेन अकस्मादेव किं ब्रह्मसूत्राणां ज्ञानं जायते? नैव जायते। तज्ज्ञानं परोक्षज्ञानम् इत्युच्यते। ब्रह्मसूत्राणां भाष्यस्य टीकाया यत् ज्ञानं भवति तत् तस्य अध्ययने एव ज्ञानं भवति। कर्मणा नैव भवति। एवञ्च परोक्षज्ञानं न भवति। साक्षात् भगवान् परोक्षज्ञानं प्रति अपरोक्षज्ञानं प्रति मध्ये यत् कारणं वर्तते तत् कारणं किम् इति अत्र अस्मिन् श्लोके प्रदर्शयति। पुनः प्रीतिं प्रार्थयते भवेत् इति प्रार्थना इदानीं पुनः क्रियते अस्मिन् श्लोके। यदङ्ग्रभिध्यानसमाधिदौतया धियानुपश्यन्ति हि तत्
चरणयोः यदङ्ग्रभिध्यानसमाधिदौतय अंगियोः चरणयोः अभिध्यानम् भगवतः चरणयोः अभिध्यानम् अभिध्यानं नाम किम् प्रत्याहारादिरूपप्रयत्नेन सन्ततचिन्तनम् अभिध्यानम् इत्युच्यते। प्रत्याहारादिद्वारा प्रत्याहारो नाम कः प्रत्याहारो नाम विषयपदार्थेभ्यः इन्द्रियाणां समाकर्षणम्। यथा इन्द्रियाणि विषयपदार्थं प्रति न गच्छति तथा इन्द्रियाणां निग्रहः अर्थात् विषयपदार्थेभ्यः इन्द्रियाणां प्रत्याहरणं तदेव प्रत्याहरणम् इत्युच्यते। पुनः पुनः यथा इन्द्रियाणि इदानीम् एकादशी भवति। इदानीं यद्यपि गृहे भक्ष्याः बहवः पदार्थाः सन्ति, भक्षयितुं योग्याः ते पदार्थाः बहवः पदार्थाः सन्ति, परन्तु तत्र अस्माकम् इन्द्रियाणि तद्दिने न गच्छेत्, तथा इन्द्रियाणां निग्रहः भवेत्। अपि च यत्र इन्द्रियाणि एतावदवधि गतानि वर्तन्ते तेषाम् इन्द्रियाणां पुनः आहरणं प्रत्याहरणं समाकर्षणम् आकृष्य भगवद् विषये मनसः स्थापनं भवेत्, तत् प्रत्याहरणम् इत्युच्यते। एवञ्च प्रत्याहरणरूपप्रयत्नेन किं कर्तव्यं सन्ततं भगवतः चिन्तनं करणीयम् इति। यद्यपि अत्रैव अहमस्मि इदानीं मत्पुरतः खाद्यानि बहूनि सन्ति, एतत् खादनीयं वा तत् खादनीयं वा इति वारं वारम् अस्माकम् इन्द्रियं तत्र गच्छति। तत्सर्वम् इदानीं तादृशविषयपदार्थेभ्यः सकाशात् इन्द्रियं समाकृष्य चक्षुषि निमील्य किं करणीयं भगवद्विषये मनसः स्थापनं भवेत्, भगवतः ध्यानं करणीयं, तदर्थं प्रत्याहरणम् आवश्यकं भवति। एवञ्च तदेव उच्यते यदङ्ग्रभिध्यानसमाधिधौतया तत् कथं सिद्ध्यते अस्माकम् इति चेत् सन्ततं यदि भगवतः चरणारविन्दयोः स्मरणं क्रियते तर्हि भगवान् अस्माकं प्रति तादृशीं शक्तिं प्रददाति। कीदृशीं शक्तिं प्रददाति यथा बलात् अस्माभिः तादृश इन्द्रियाणां विषयपदार्थेभ्यः समाकृष्य भगवति स्थापनार्थं या शक्तिरावश्यकी वर्तते तां शक्तिं प्रददाति भगवान्। कदा प्रददाति यदा वयं निरन्तरं भगवतः चरणयोः चिन्तनं कुर्मः तदानीं तां शक्तिं सः ददाति, तदेव उच्यते। अनन्तरं किं भवति समाधिर्भवति। अनन्तरं किञ्चित् किञ्चित् भगवतः चिन्तनं भगवत्स्मरणं क्रियते। समाधिर्नाम का समाधिः नाम ध्यानं धारणा ध्यानं समाधिः इत्युच्यते। धारणा क्रियते भगवदवयवानां प्रत्येकरूपेण भगवदवयवानां चिन्तनं तत् धारणा भवति। अनन्तरं ध्यानं भवति, निरन्तरं भगवद्विषयकस्मृतिः ध्यानं भवति। अनन्तरं समाधिः भवति। यदा कश्चित् योगी स्व आत्मनि स्थितस्य परमात्मनः विषये मनसः स्थापनं करोति तत्रैव रमते, तन्मनः बहिर्नागच्छति। बहिः यः कोऽपि भवेत्
यत्किमपि सः कुर्यात् अन्यः अस्माकं भगवदित्तरत्र यदि मनः न चलति तर्हि सा अवस्था समाध्यवस्था इत्युच्यते। अर्थात् निरन्तरचिन्तनं, तत्रापि अप्रयत्नेन चिन्तनं, विशेषप्रयत्नेन विनापि झटिति भगवत्समीपं प्रति यदि अस्माकं मनः गच्छति तर्हि समाधिः इत्युच्यते। एवञ्च यदङ्ग्रभिध्यानसमाधिधौतया एवञ्च समाधिना अनन्तरम् अभिध्यानम्, अभिध्यानेन समाधिना च किमस्माकम् उपलभ्यते इति चेत् ताभ्यां धौतया विशुद्धया धिया, समाधि अवस्था आपन्नेन पुरुषेण अभिध्यानेन च पुरुषस्य किम् उपलभ्यते? धिया अनुपश्यन्ति। धिया अंतःकरणविशेषेण आत्मनः परमात्मनः तत्त्वं स्वयोग्यं पश्यन्ति। स्वयोग्यतानुसारेण भगवतः साक्षात्कारः अस्माकं जायते, अपरोक्षज्ञानं भवति। कदा भवति? समाधिना अभिध्यानेन, अभिध्यानेन समाधिना धिया धौतया धिया शुद्धीभूतेन अंतःकरणेन तत्त्वम् आत्मनः तत्त्वम् अनुपश्यन्ति। आत्मनः तत्त्वं स्वरूपं स्वस्य योग्यतानुसारेण भगवतः तत्त्वं स्वरूपं ते पश्यन्ति इत्यर्थः। वदन्ति च एतत् कवयो यथा रुचि। अपि च कवयः ज्ञानिनः बहवः योगिनः सन्ति, ते किं कुर्वन्ति? एवं रूपेण साधनं विधाय बहुकालपर्यन्तं प्रयत्नं विधाय अनन्तरं भगवद्दर्शनम् अपरोक्षज्ञानं प्राप्नुवन्ति। एवञ्च तादृशभगवत्साक्षात्कारं कृत्वा दृष्ट्वा च तदेव उच्यते। तैः किं क्रियते? दृष्ट्वा एतत् परमात्मतत्त्वं यथा रुचि दृष्ट्वा श्रोतॄणां रुच्यनुसारेण वदन्ति उपदिशन्ति। इदानीं मध्वाचार्यः वर्तते, चैतन्यप्रभुः वर्तते, भगवतः साक्षात्कारं कृतवन्तः। भगवतः साक्षात्कारं कृत्वा यथा तैः भगवत्तत्त्वं दृष्टं तेनैव प्रकारेण भक्तान् उद्दिश्य ते उपदिशन्ति। यदङ्ग्रभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति च एतत् कवयो यथा रुचि। यथा योग्यं ते कवयः पंडिताः ज्ञानिनः यथा रुचि रुच्यनुसारेण तत्तश्रोत्रानुकूल्यं दृष्ट्वा वदन्ति उपदिशन्ति च। वदन्ति यथा रुचि, वदन्ति अर्थात् उपदिशन्ति। तादृशः समे मुकुन्दः एतादृश सौकर्यं शक्तिं कः ददाति अस्माकं? भगवान् श्रीकृष्णः मुकुन्दः। समे मुकुन्दः भगवान् प्रसीदताम्। अतः तादृशसामर्थ्यशाली वर्तते भगवान् श्रीकृष्णः। सदुकृष्णः मे मां प्रति प्रसन्नो भवतु इति प्रार्थना क्रियते अत्र। समे मुकुन्दो भगवान् प्रसीदताम्, मां प्रति प्रसीदताम्। सः मुकुन्दः नाम मोक्षप्रदः इत्यर्थः। मुकुन्दः मोक्षप्रदः प्रसीदताम्। अनेन अपरोक्षज्ञाने उक्तरूप समाधिः अवान्तरकारणम्। एवञ्च समाध्यवस्थापन्नः पुरुषः अपरोक्षज्ञानं प्रति अधिकारी भवति। एवञ्च समाधिः अवान्तरकारणं स्वयोग्यगुणकस्य हरेः परोक्षज्ञाने च दृष्टपरमात्मस्वरूपाणाम् उपदेश एव इत्युक्तं भवति।
परोक्षज्ञाने च दृष्टपरमात्मस्वरूपाणाम् उपदेश एव एतत् कारणं भवति। ये परमात्मतत्त्वं पश्यन्ति, परमात्मतत्त्वं ये पश्यन्ति तेषामपि पूर्वम् अन्येषां दृष्टतत्त्वानाम् उपदेशसम्भवात्। अतः पूर्वं ये परमात्मतत्त्वं दृष्टाः तेऽपि उपदेशं कुर्वन्ति। मुकुन्द इत्यनेन अत्र परमसाध्यप्रदर्शकेन ब्रह्मगतिम् इत्यत्र यद् ब्रह्मरूपां गतिम् इति व्याख्यानं तदपि विवृतम्। अतः मुकुन्दः इति मोक्षप्रदाता स एव भवति, स एव समाध्यवस्थापन्नस्य पुरुषस्य अनन्तरं ब्रह्मज्ञानं जायते। तस्य ब्रह्मज्ञानेन आत्मावारे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्या इत्युक्तदिशा ब्रह्मज्ञानसमानन्तरं तस्य पुनः भगवदपरोक्षज्ञानं जायते इति उक्तम् अत्र। यदङ्घ्र्यभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः। यदङ्घ्र्यभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः। वदन्ति च एतत् कवयो यथा रुचि समे मुकुन्दो भगवान् प्रसीदताम्। वदतु। यदग्र्यभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः। वदन्ति चैतत् कवयो यथा रुचि समे समे मुकुन्दो भगवान् प्रसीदताम्। प्रसीदताम्। प्रसीदतां प्रसीदेतां प्रसीदन्ताम् लोट्लकार। आत्मनेपदे। वदतु, अन्यः वर्तते वा? अलेक्सान्दर् वर्तते? प्रायः वदन्नस्ति, न श्रूयते। Александр, вас не слышно. किञ्चित् श्रूयते। एवं वा? मास्तु। प्रचोदिता येन पुरा सरस्वती वितन्वताजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किलास्यतः समे ऋषीणां वृषभः प्रसीदताम्। पुनः इदानीं स्वगुरुभूतस्य व्यासरूपस्य भगवतः प्रीतिं प्रार्थयते। इदानीं शुकाचार्यः किं करोति? शुकाचार्यस्य गुरुः कः? पितापि स एव, उपदेशकः गुरुरपि स एव। कः? वेदव्यासः। इदानीं भगवतः वेदव्यासस्य प्रीतिं सः शुकाचार्यः प्रार्थयते। गुरुभूतस्य व्यासरूपस्य भगवतः प्रीतिं। प्रचोदिता येन पुरा सरस्वती वितन्वता अजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किलस्यतः समे ऋषीणां वृषभः प्रसीदताम्। ऋषीणां वृषभः सः मे प्रसीदताम् इत्युच्यते। ऋषीणां नाम ज्ञानिनां ऋषभः श्रेष्ठः। ज्ञानिषु कः श्रेष्ठः वर्तते? वेदव्यासः एव। एवञ्च ऋषीणां ऋषभः श्रेष्ठः व्यासः मे प्रसीदताम् इति उक्तम् अत्र। यतः इदानीं तदुच्यते प्रचोदिता येन पुरा पूर्वम् इत्यर्थः। आदिसृष्टिकाले अजस्य उत्पत्तिशून्यस्य सृष्टिकर्तुः नारायणस्य हृदि अंतःकरणे सतीं विद्यमानां सरस्वतीं वेदवाचां स्थितिं शिक्षादि उक्तस्वरवर्ण
कर्मादिरूपां कालादिबलेन उत्सन्नम् अर्थात सृष्टिकाले भगवान् श्रीकृष्णः एक एव आसीत्। अनन्तरं तस्य नाभिमध्ये पद्मं समजनि। पद्मे पुनः चतुर्मुख ब्रह्मा अवततार। चतुर्मुख ब्रह्माणम् उद्दिश्य वेदान् उपदिदेश भगवान् श्रीकृष्णः। तदेव प्रथमश्लोके भागवते उक्तं जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्म हृदय आदिकवये तेने ब्रह्म हृदय आदिकवये यहाँ ब्रह्म हृदय आदिकवये ब्रह्म उक्तम इत्येव वर्तते। अर्थात आदिकविः चतुर्मुख ब्रह्मा वर्तते। तस्य हृदा प्रीत्या वेदम् उपदिदेश कः नारायणः इति तत्र उक्तं। तदेव इदानीम् उच्यते सृष्टौ आदिसृष्टौ अजस्य उत्पत्तिशून्यस्य अजः। अजः कः? भगवानेव अजः। न जायते इति अजः। कदापि भगवतः जन्म नास्ति, नाशोऽपि नास्ति, देहसम्बन्धोऽपि नास्ति। ज्ञानानन्दमयस्वरूपः भगवान् वर्तते। अतः अजस्य तदेव उक्तम् अजस्य उत्पत्तिशून्यस्य सृष्टिकर्तुः नारायणस्य हृदि तस्य अंतःकरणे सतीं विद्यमानां वेदवाचां स्थितिं स्वती स्थितिम् इति वर्तते। वेदवाचां स्थितिं शिक्षा कर्मादिरूपां कालादिबलेन उत्सन्नम्। कालबलेन लोके प्रलयकाल आगतः इति कृत्वा लोके उत्सन्नम् आसीत्। परन्तु सर्वोऽपि वेदः भगवतः मनसि पूर्णरूपेण उपस्थितः। सर्वोऽपि वेदः तम् एव वेदं चतुर्मुखब्रह्मणे उपदिदेश आदौ सृष्टिकाले एव भगवान् श्रीकृष्णः विष्णुः। तदेव उच्यते कालादिबलेन उत्सन्नं सरस्वती सतीं स्थितिं हृदि येन पुरा प्रचोदिता सरस्वती। तदेव उच्यते वितन्वता विस्तारं कुर्वता यत् स्वर्णवर्णाद्युपेतो वेदः आदिसृष्टौ नारायण अन्तःकरणे स्थितः तत्स्वरवर्णक्रमाद्युपेततयैव वेदम् उद्धर्तुकामेन तत्र वितन्वता इति वर्तते। वेदम् उद्धर्तुकामेन भगवता येन व्यासेन प्रचोदिता सती चोदिता सती इयं सरस्वती। सरस्वती नाम वेदवाणी स्वलक्षणा वर्तते। स्वानि लक्षणानि यस्या सा स्वलक्षणा वेदवाक् वेदवाणी आस्यतः। आस्यतः नाम यस्य मुखात् यस्य भगवतः श्रीकृष्णस्य मुखात् प्रादुरभूत् व्यक्ता अभूत्। अर्थात् प्रलयकाले सर्वोऽपि वेदः क्रमवर्णविशिष्टतया योऽयं वेदः इदानीम् उपलब्धो वर्तते। या आनुपूर्वी इदानीं दृष्टा अस्ति। आनुपूर्वी मता आनुपूर्वी विशिष्टा वेदवाणी तत्र भगवतः मनसि स्थिता पूर्वम्। अर्थात् अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजम् इति वर्तते। इयमेव आनुपूर्वी तदानीं भगवतः मनसि आसीत् प्रलयकाले। अग्निम् इत्यत्र
वह्निमीळे इति तदर्थक अपरशब्दः कदापि न भवति। यथा योऽयं क्रमः वर्तते, तादृशक्रमविशिष्टवर्णानां समुदायः वर्तते, अनादिकालतः वर्तते, स एव वेदः। तादृशवेदः आनिपूर्वी विशिष्टत्वेन भगवतः मनसि सृष्टिकाले स्थितः वेदः स्थितः वर्तते। इदानीं किं सञ्जातं सृष्टिकाले? आस्यतः भगवन्मुखात् तत् पुनः किमभूत्? प्रादुरभूत्, व्यक्ता अभूत्। सा वेदवाणी भगवन्मुखात् व्यक्ता। कुतः? सा वेदवाणी वेदव्यासस्य मुखात् इति ज्ञातव्यम्। व्यक्ताभूत् किल इति श्रुत्यादिसंवादम् अत्र दर्शयति। अतः सः ऋषीणां ऋषभः व्यासः मे प्रसीदताम् इति उक्तम्। इत्यनेन इतरेषामिव न प्रणिधानादिरूपप्रयत्नसा। अत एव उक्तं प्रचोदिता इति, चोदिता इति उक्तं। पुनः सृष्टिकाले भगवान् वेदं न वेदं न लिखितवान्, प्रचोदिता इति उक्तम्। अतः येन प्रचोदिता, अतः पूर्वमेव आसीत् स्थितस्यैव वेदस्य ब्रह्माणमुद्दिश्य उपदेशः कृतः इत्येव ज्ञातव्यम्। यतः स तु वेदः अपौरुषेयः, केनापि पुरुषेण नैव निर्मितः। सर्वदा स तु वेदः नित्यः वर्तते। नित्यो नित्यश्चेतनश्चेतनानाम् इति भगवन्तम् उद्दिश्य यथा उच्यते, अनादिनिधना सा नित्या इति वेदः एव वेदस्य नित्यत्वं वदति। अतः नित्या या वाणी वर्तते तां वाणीं सृष्टिकाले भगवान् श्रीकृष्णः विष्णुः नारायणः स एव चतुर्मुखब्रह्माणम् उद्दिश्य उपदिदेश। तदुक्तं प्रचोदिता येन पुरा सरस्वती वितन्वताजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किल अस्यतः समे ऋषीणां वृषभः प्रसीदताम्। ऋषीणां वृषभः व्यासः मम प्रसीदताम्, प्रसन्नो भवतु इति प्रार्थना क्रियते। श्लोकम् एकदा पठतु। प्रचोदिता येन पुरा सरस्वती वितन्वता जस्य सतीं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किल यतः समे ऋषीणां वृषभः प्रसीदताम्। हरे नमः। श्रीकृष्णार्पणमस्तु।